दशकं 80 स्यमन्दग उपाख्यानम् सत्राजिदस्त्वं मदलुब्धवदर्कलब्धम् दिव्यं स्यमन्दगमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलदो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसीं मांसभ्रमवशात् कवीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसु सत्राजिद्गिरमनुजनास्त्वामणिहारम् जनानां पीयूषं भवति गुणिनां दोषकणिकाम् ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपर प्रसेनं तं दृष्ट्वा हरिमभिगदो भूकविगुहां भवन्तमभितर्करयन्न दिवया ज्वयं जाम्बवान् मुकुन्दः शरणं हिमां क इह रोधुमित्यालपन् विभोरकुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यदितभक्तचूडामणिः बुद्ध्वा दतेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन्ननुमागाय सपदि च सत्राजिते मणिं प्रदाम् तदनुख सकलु व्रीलालोला विलोल विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदिदमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादात्मणिं गहनाशय व्रीलाकुलां रमयदि त्वयि सत्यभामां कौन्तेयदाह कथयाद कुरून् प्रयाते हि गान्धिनेय कृतवर्मगिरा निपात्य सत्राजिदं शतधनुर्मणिमाजहार शोकात् कुरूनुपगदामवलोक्य कान्ताम् हत्वा द्रुतं शतधनुं समहर्षयस्ताम् रत्ने सशङ्न इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धातराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजिदः कुचरितस्य युयोज हिंसाम् अक्रूरदो मणिमना हृतवान् पुनस्त्वं तस्यैव भूति भूपददातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरसः हि गान्धिनेयः तस्यैव कापदमधिकदमीश जातां विज्ञानवान् प्रशमवां नखं मृत्युदीर्णं गर्वं ध्रुवं शमयितुं भवदा कृतैव यादं भयेन कृतवर्म युधं पुनस्ता आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विधिनाय तुष्यन् भामकुजान्दरशय पवनेशपाया सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते।